मैत्रेयं नमस्कृत्य तदुक्ति परिभाव्य च व्याकरण सिद्धांत कौमुदीयं विरच्यते। तकारान्तेषु भवच्छब्दः दृष्टः, तत्र डवतु प्रत्ययान्तः अपि वर्तते, शतृ प्रत्ययान्तः अपि शब्दः वर्तते। द्वयोः अपि प्रक्रिया दृष्टा। रूपभेदः वर्तते। डवतु प्रत्ययान्तश्चेत् भवान्, शतृ प्रत्ययान्तश्चेत् भवन्, दीर्घः न भवति। अग्रिमः ददत् शब्दः। दा धातोः शतृ प्रत्यये कृते दा धातुः जुहोत्यादि गणे वर्तते। अतः जुहोत्यादिगणे विद्यमानश्चेत् जुहोत्यादिभ्यः श्लुः, तत्र शप् प्रत्ययस्य श्लु भवति। श्लु इति लोपस्य संज्ञा, प्रत्ययलोपस्य एव लुक् इत्यपि संज्ञा वर्तते। श्लु इत्यस्ति, लुक् इत्यस्ति, एवञ्च प्रत्ययस्य श्लु भवति। तदा प्रत्ययस्य लोपः श्लु भवति इत्युक्ते लोपे कृते द्वित्वं भवति। अतः दा इत्यस्ति, दा दा इति द्वित्वं। ततः अभ्यासस्य ह्रस्वः ददा, ततः आकारस्य लोपः ददत् इति प्रातिपदिकम्। ददत् इत्यस्मात् इदानीं सुप्रत्ययः। अत्र काचित् संज्ञा दीयते, अभ्यस्तम् इति काचित् संज्ञा। उभे अभ्यस्तम् इति सूत्रम्। षाष्ठद्वित्वप्रकरणे ए द्वे विहिते ते उभे समुदिते अभ्यस्तसंज्ञे स्युः। षाष्ठद्वित्वप्रकरणे इत्युक्तं। द्वित्वप्रकरणम् अष्टाध्याय्यां स्थानद्वये वर्तते। षष्ठे अध्यायेऽप्यस्ति, अष्टमे अध्यायेऽप्यस्ति। तत्र षष्ठे अध्याये विद्यमानं द्वित्वप्रकरणं षाष्ठद्वित्वप्रकरणम् इति कथ्यते। एवञ्च षाष्ठद्वित्वप्रकरणे ए द्वे विहिते, एयोः द्वित्वं विहितम्। अत्र दाधातोः द्वित्वं षाष्ठद्वित्वप्रकरणे विद्यमानेन सूत्रेण भवति। श्लौ इति सूत्रं वर्तते षष्ठे अध्याये प्रथमे पादे, तेन सूत्रेण द्वित्वम्। अतः अत्र द्वित्वं षाष्ठद्वित्वप्रकरणे विद्यमानेन सूत्रेण। तस्मात् षाष्ठद्वित्वप्रकरणे ए द्वे विहिते ते उभे समुदिते, अस्य समुदायस्य ददा इति समुदायः, अस्य समुदायस्य अभ्यस्तम् इति संज्ञा। ते उभे समुदिते अभ्यस्तसंज्ञे स्तः। एवञ्च यस्य द्वित्वे कृते यः समुदायः सिद्ध्यति तस्य समुदायस्य अभ्यस्तम् इति संज्ञा। तस्य किं प्रयोजनम् अत्र इति चेत् अग्रिमं सूत्रं वर्तते न अभ्यस्तात् शतुः। अभ्यस्तात् परस्य शतुः नुम् न स्यात्। अभ्यस्तात् परस्य शतुः शतृप्रत्ययस्य नुमागमः न भवति। यदि अन्यः कोऽपि शब्दः पठत् शब्दश्चेत् पठन् नुमागमः भवति। पठन्, पठन्तौ, पठन्तः, सर्वत्र नुमागमः वर्तते। किन्तु अभ्यस्तात् परस्य शतुः नुमागमः न भवति। अतः धातुः जुहोत्यादिगणे वर्तते चेत् तदा नुमागमः न भवति। किमर्थं? जुहोत्यादिगणे ये धातवः वर्तन्ते तेषां द्वित्वमस्ति। एवञ्च अत्रापि द्वित्वं वर्तते इति कारणेन शतुः नुमागमः न भवति। अतः प्रथमाविभक्तौ एकवचने ददत् सु प्रत्ययस्य लोपः सुहर्याभ्यो इत्यनेन ददत् जलां जशोन्ते ददद् वावसाने ददत् ददद् इति रूपद्वयम्। अतः अत्र ददत् इत्येव रूपं, नुमागमः ददन् इति रूपं न भवति। एवं ददत्, ददतौ, ददतः
इत्यादीनि रूपाणि। अग्रे तत्र अभ्यस्तसंज्ञा विधायकम् इतोप्येकं सूत्रं वर्तते। जक्षित्यादयः षट् इति। षड् धातवः अन्ये जक्षितिश्च सप्तमः एतेभ्यः एते अभ्यस्तसंज्ञाः स्युः। सप्तधातूनाम् अभ्यस्तसंज्ञा विधीयते। एते धातवः जुहोत्यादिगणे न सन्ति, अतः तत्र वर्तन्ते चेत् अभ्यस्तसंज्ञा लभ्यते एव। एते अन्यस्मिन् गणे विद्यमानाः धातवः, अतः सूत्रान्तरेण अभ्यस्तसंज्ञा दीयते। सप्तधातवः जक्षित्यादयः षट् इति वर्तते सूत्रे। तत्र इत्यादयः षट् जक्षधातुं विहाय अन्ये षट् सन्ति इत्यर्थः। अतः जक्षधातुः अपि योज्यते चेत् सप्तधातवः भवन्ति। अतः एव वृत्तौ षड्धातवः अन्ये इति लिखितम्। इत्यादयः षट् जक्षितिश्च एकः सप्तमः। एतेषां सप्तधातूनाम् अभ्यस्तसंज्ञा वर्तते। अभ्यस्तसंज्ञा अस्ति चेत् ततः शत्रुप्रत्यये कृते नुमागमः न भवति। अतः जक्षत् अत्रापि जक्षन् इति रूपं न भवति, नुमागमः नास्ति। जक्षत् जक्षतौ जक्षतः इत्येव। जक्ष भक्षण हसनयोः इति धातुः। अग्रिमः जागृनिद्राक्षये इति धातुः। जागर्ति इति लट्लकारे तस्य शत्रुप्रत्यये तस्मात् शत्रुप्रत्यये कृते जाग्रत् इति रूपं। जाग्रत् जाग्रतौ जाग्रतः। एवं दरिद्रा दुर्गतौ इति धातुः। दरिद्रत् इति रूपम्। ततः शासु अनुशिष्टौ इत्यस्य शासत् शासन् इति न भवति, शासत् इति रूपम्। चकास्रदीप्तौ चकासत्। अस्तु। एवञ्च इतोपि धातुद्वयमस्ति, दीथि वेवि। तद्विषये अग्रे उक्तं। दीथि वेव्योः ङित्वे अपि, यद्यपि दीथीङ् वेवीङ् इति धातुपाठे वर्तते, नकारः पठितः। ङित् चेत् अनुदात्त ङित आत्मनेपदम् इत्यनेन आत्मनेपदप्रत्ययः भवेत्। किन्तु दीथि वेव्योः ङित्वेपि छान्दसत्वात् एतौ धातु छान्दसौ व्यत्ययेन परस्मैपदं, किन्तु अनयोः परस्मैपदप्रत्ययः एव भवति छान्दसत्वात्। अतः दीध्यत् वेव्यत् इति शत्रुप्रत्ययान्तं रूपम्। अस्तु। इति तकारान्त शब्दाः समाप्ताः। ततः परं पकारान्त शब्दः गुप् इति। गुपो रक्षणे इति धातुः, तस्मात् क्विप् प्रत्यये कृते गुप् इत्येव प्रातिपदिकम्। तस्य गुप् झलाञ्जसोन्ते गुप्, वावसाने गुप् गुब्। गुप् गुब् गुपौ गुपः, गुपं गुपौ गुपः। गुभ्यां जस्त्वं भवति पदान्ते। हलादिप्रत्यये परे पदसंज्ञा वर्तते, अतः झलां जसोन्ते इत्यनेन जस्त्वे गुभ्याम् इत्यादि। अस्तु। इति पकारान्तः शब्दः। अग्रे षकारान्त शब्दाः। तत्र प्रथमः तादृश शब्दः। तादृश इत्यत्र दृशधातोः कृत् प्रत्ययः भवति। तत्सम्बद्धं सूत्रं वर्तते। त्यदादिषु दृशो अनालोचने कञ्च त्यदादिषु उपपदेषु। त्यदादयः के? त्यदादयः सर्वादिगणे वर्तन्ते। त्यद् तद् एतद् इदम् अदस् इत्यादि शब्दाः वर्तन्ते। त्यदादयः त्यदादीनाम् अह इत्यपि सूत्रमस्ति। एवञ्च बहुत्र त्यदादयः पठिताः। सर्वादिगणे विद्यमानाः केचन शब्दाः त्यदादयः। तेषु उपपदेषु सत्सु किं भवति? अनालोचने, आलोचनं ज्ञानम्, अनालोचने अज्ञान, ज्ञानभिन्नार्थक दृशधातोः कञ् प्रत्ययः भवति।
कञ् च इत्यस्ति चकारेण क्विन् प्रत्ययः अपि भवति एवञ्च दृशधातोः कञ् प्रत्ययः अथवा क्विन् प्रत्ययः भवति तदादिषु उपपदेषु अतः किम् उदाहरणार्थं तद् दृश तच्छब्दः वर्तते अतः दृशधातोः क्विन् प्रत्ययः क्विन् प्रत्यये सर्वेपि वर्णाः लुप्यन्ते इदानीं तद् दृश् इति स्थिते अग्रिमं सूत्रम् आ सर्वनाम्नः सर्वनाम्नः आकारः अन्तादेशः स्यात् दृग् दृश वतुषु एतेषु शब्देषु परेषु अत्र दृश् अस्ति एवं दृग् दृश वतुषु एतेषु परेषु सर्वनाम्नः आकारः अन्तादेशः भवति दृक् इत्यनेन क्विन् प्रत्ययान्तः गृह्यते दृश इत्यनेन कञ् प्रत्ययान्तः गृह्यते दृग् दृश इत्यस्ति यतः कञ् प्रत्यये अकारः अवशिष्यते अतः अकारान्तः शब्दः भवति तादृशः एतादृशः अयम् अकारान्तः शब्दः अत्र कञ् प्रत्ययः तादृक् एतादृक् इत्यादौ क्विन् प्रत्ययः अस्तु एवञ्च सर्वनाम्नः आकारः अन्तादेशश्चेत् त आ दृश सवर्णदीर्घः तादृश तादृश इति प्रातिपदिकं षकारः अस्ति अन्ते अतः व्रश्च भ्रश्च सृज मृज यज राज भ्राज छ शां षकारः छशां शः षकारः अस्ति अन्ते अतः शः मूर्धन्यः षकारः आदिश्यते तादृश अतः छलां जशोन्ते तादृड् इदानीं क्विन् प्रत्ययस्य कुः इति सूत्रेण कुत्वे तादृग् तस्य वावसाने इत्यनेन चत्वे तादृक् तादृक् तादृग् इति रूपद्वयं सिद्ध्यति अस्तु प्रक्रिया दत्ता अस्ति कुत्वस्य असिद्धत्वात् व्रश्च कुत्वं तु परमस्ति त्रिपाद्यां ततः प्राग् व्रश्च हश्च इति षत्वविधायकं सूत्रं वर्तते अतः कुत्वस्य असिद्धत्वात् व्रश्च इति शः तस्य जस्त्वेन डः तस्य कुत्वेन क्विन् प्रत्ययस्य कुः इत्यनेन गः तस्य चर्त्वेन वावसाने इति चर्त्वेन पक्षे कः तादृक् तादृग् इति रूपद्वयं तादृशौ तादृशः तादृशं तादृशौ तादृशः इत्यादीनि रूपाणि षत्व अपवादत्वात् कुत्वेन खकारः इति अपरः पक्षः अत्र किमुक्तं कुत्वस्य असिद्धत्वात् षत्वम् इत्युक्तं केचन किं वदन्ति कुत्वं व्रश्च भ्रश्च इति षत्वस्य अपवादसूत्रम् अतः अत्र असिद्धत्वं वक्तुं न शक्यते त्रिपाद्याम् अपवादसूत्रम् अस्ति चेत् असिद्धत्वं नास्ति अन्यत्र अपवादसूत्रं विहाय अन्यत्रैव असिद्धत्वम् अतः इदम् अपवादसूत्रमस्ति तस्मात् तादृश इति स्थिते साक्षादेव कुत्वं कर्तव्यम् इति केषाञ्चित् मतं तदा किं भवति षत्वस्य अपवादत्वात् कुत्वेन खकारः तदा प्रक्रिया कथं कर्तव्या भवति तदा षत्वं कर्तुं न शक्यते साक्षात् खकारः कर्तव्यः भवति तादृक् महाप्राणः षकारः अतः आदेशः अपि महाप्राणः एव तादृक् अग्रे खकारः इति कैयट हरदत्तादि मते कैयटस्य हरदत्तः अन्ये च केचन वदन्ति हरदत्तादि मते तु चर्त्वा भावपक्षे खकारः एव श्रूयते अतः चर्त्वं न भवति चर्त्वा अभावपक्षे विकल्पेन चर्त्वं चर्त्वा भावपक्षे महाप्राणः खकारः एव श्रूयेत
न तु गकारः जस्त्वं प्रति कुत्वस्य असिद्धत्वात्। किमर्थं जस्त्वं न भवति? जस्त्वं प्रति कुत्वस्य असिद्धत्वात्। जस्त्वं विधायकं झलां जशोन्ते इति सूत्रं प्रति इदं कुत्वम् असिद्धम्, अतः झलां जशोन्ते इति सूत्रं न प्रवर्तते। अतः साक्षात् वावसाने इति क्रियते चेत् तादृक् तादृक् इति रूपद्वयं स्यात्। अथवा दिगादिभ्यो यत् निर्देशात् न असिद्धत्वम् इति वा बोध्यं। पाणिनिना दिगादिभ्यः दिश् दिगादिभ्यः इति प्रयुक्तम्, अर्थात् तत्र जस्त्वं कृतमस्ति। एवञ्च पाणिनिना एव जस्त्वं कृतम् इत्यतः कुत्वं प्रति जस्त्वम् इति वा स्वीकृत्य तादृक् तादृक् इति रूपं साधनीयम्, अन्यथा तादृक् तादृक् इति रूपद्वयं सिद्ध्यति। इदं किम्? अपवादपक्षे षत्वं प्रति कुन् प्रत्ययस्य कुः इति सूत्रम् अपवादः इति पक्षे एवं प्रक्रिया कर्तव्या। अस्तु, अस्ति वा? अग्रे अग्रिमः विषप्रवेशने इति धातोः क्विप् प्रत्ययः विश् इति प्रातिपदिकं, तस्य भ्रश्च भ्रश्च इति सूत्रेण षत्वं, एवञ्च विश् इत्यस्ति षत्वं चेत् विश् मूर्धन्यः, जस्त्वं जलां दशवन्ते विड् वावसाने विट् विड् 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 विषौ विषः विषं विषौ विषः इत्यादीनि रूपाणि। ततः नश अदर्शने इति धातोः नश्यति, नश धातोः क्विप् प्रत्ययः, एवञ्च क्विप् प्रत्यये कृते नश् इत्येव प्रातिपदिकं, तस्मात् सु प्रत्यये हन्याभ्यो इति प्रत्ययस्य लोपे अग्रिमं सूत्रं नशेर्वा, नशेः कवर्गः अन्तादेशः वा स्यात् पदान्ते। च पदान्तत्वं वर्तते, अतः नशेः विकल्पेन कवर्गादेशः कवर्गादेशः भवति चेत् तदा नक् नग् इति रूपद्वयं, यदि कवर्गादेशः न भवति तदा व्रश्च भ्रश्च इति पूर्ववत् विट् विट् षकारे कृते तस्य जस्त्वे चर्त्वे नक् नट् नट् इति रूपद्वयं, एवञ्च चत्वारि रूपाणि भवितुमर्हन्ति एकवचने। अग्रे यत्र पदसंज्ञा वर्तते तत्र सर्वत्रापि कुत्वं विकल्पेन नग्भ्यां नट्भ्याम् इत्येवं प्रक्रिया। अस्तु, ततः स्पृश धातोः उदाहरणं घृतस्पृश् इति प्रातिपदिकं, घृतं स्पृशति इत्यर्थे। तत्र सूत्रं वर्तते स्पृशः अनुदके क्विन्, अनुदके सुपि उपपदे स्पृश धातोः क्विन् स्यात्। उदकशब्दभिन्नः कश्चन शब्दः भवेत् उपपदत्वेन, तदा स्पृश धातोः क्विन् प्रत्ययः भवति। एवञ्च अत्र घृतस्पृश् घृतं स्पृशति इत्यर्थे घृतस्पृश् क्विन् प्रत्यये कृते घृतस्पृश् इत्येव प्रातिपदिकं, क्विन्नन्तम् इदम् इत्यतः क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वं भवति, अतः घृतस्पृक् घृतस्पृग् घृतस्पृशौ घृतस्पृशः इत्यादीनि रूपाणि। क्विन् प्रत्ययः यस्मात् इति बहुव्रीह्याश्रयणात् क्वित्यपि कुत्वं, यस्मात् क्विन् प्रत्ययः भवितुम् अर्हति तस्मात् तस्य कुत्वं भवति इत्यर्थः। क्विन् प्रत्ययः भवेदेव इति नास्ति। स्पृशधातोः क्विन् प्रत्ययः वर्तते इत्यतः यदा क्विन् प्रत्ययः न भवति तदा अपि कुत्वं भवत्येव, अतः एव स्पृश् केवलं स्पृश धातोः क्विन् प्रत्यये कृते उपपदे सत्येव क्विन् प्रत्ययः, उपपदाभावे क्विन् भवति। स्पृश धातोः क्विन् प्रत्यये कृते इदानीमपि कुत्वं भवति, अतः स्पृक् स्पृशौ स्पृशः इत्यादीनि रूपाणि।
एव भवन्ति। अस्तु, इति शकारान्त शब्दाः समाप्ताः। ततः मूर्धन्य शकारान्त शब्दाः। अग्रिमः धृष निधृषा इति धातुः, तस्मात् क्विन् प्रत्ययः तदेव अस्ति। निधृषा प्रागल्भे इति धातोः ऋत्विक् इत्यादिना क्विन् प्रत्यये क्विन् द्वित्वम् अन्तोदात्तत्वं च निपात्यते। इदं सर्वं ऋत्विक् इति सूत्रेण निपात्यते, द्वित्वमपि तेनैव सूत्रेण। अतः तत्र प्रातिपदिकं दधृष् इति। दधृष् इति प्रातिपदिकम्। अस्य किं भवति प्रक्रिया तदत्ता। कुत्वात् पूर्वं जस्त्वेन डः, आदौ जस्त्वं, तेन डकारः दधृड्, ततः कुत्वेन दकारः कुन् प्रत्ययस्य कुः इत्यनेन ददृग्, ततः ददृक्, दधृक् ददृग् इति रूपद्वयं। धृष्णोति इति दधृक् दधृक्, दधृषौ दधृषः, ददृग्भ्यां सर्वत्र कुत्वं भवति पदान्ते। अस्तु, अग्रिमः शब्दः रत्नानि मुष्णाति, उषस्तेये इति धातुः। रत्नानि मुष्णाति इति रत्नमुष् इति प्रातिपदिकम्। अत्र रत्नमुष् षकारः वर्तते। झलां जशोन्ते इत्यनेन जष्ट्वे कृते रत्नमुड्, वावसाने रत्नमुट् रत्नमुड्, रत्नमुषौ रत्नमुषः इत्यादीनि रूपाणि। अत्र क्विन् प्रत्ययः नास्ति, कुप् प्रत्ययः, अतः कुत्वं नास्ति। अयं भेदः पूर्वस्य अस्य च। अग्रिमः शब्दः षष्, संख्यावाचकः शब्दः। षष् शब्दात् द्वितीय बहुवचनान्तः शश जस्, षड्भ्यो लुक् इत्यनेन प्रत्ययस्य लुक् भवति। ततः झलां जशोन्ते इत्यनेन जस्त्वं, षड् वावसाने षट् षड्, षड्भिः पदसंज्ञा अस्ति, अतः जस्त्वं। षड्भ्यः षड्भ्यः, षण्णाम्, इदम् एतस्य प्रक्रिया पूर्वं हल् सन्धि प्रकरणे दृष्टा अस्ति। शश नाम कृत्वसन्धौ आगतमिदम्। शश आम् नुडागमः भवति षट् चतुर्भ्यश्च इति सूत्रेण। अतः शश नाम इदानीं ष्टुत्वं, शश नाम न पदान्ता टोः अनाम् इत्युक्तम्। नाम शब्दस्य नाम इत्यस्य ष्टुत्वम् अस्ति एव इति तत्र उक्तमस्ति। ष्टुत्वविधायके ष्टुत्वसन्धेः अपवादः न पदान्ता टोः अनाम्। अतः शश नाम अत्र ष्टुत्वं भवति चेत् शशो नाम। ततः यरोनुनासिके अनुनासिको वा इत्यत्र प्रत्यये भाषायां नित्यम् इत्यस्ति। अतः प्रत्यये परे नित्यम् अनुनासिकः भवति चेत् षण् नाम षण्णाम् इति रूपम्। अत्र लिखितमस्ति षट्चतुर्भ्यश्च इति नुट् अनाम् इति पर्युदासात् न ष्टुत्वनिषेधः, अतः ष्टुत्वं भवत्येव। यरोनुनासिके इति विकल्पं बाधित्वा प्रत्यये भाषायां नित्यम् इति वचनात् नित्यम् अनुनासिकः षण्णाम्। षट्सु षट्सु, तत्र षड्सु इति स्थिते डस्सी थुट् इत्यनेन धुडागमः। ततः खरिच इत्यनेन चर्त्वम्। षट्सु विकल्पेन धुट्, अतः रूपद्वयं षट्सु षट्सु। तदन्तविधिः, तदन्तस्यापि ग्रहणं भवितुमर्हति। अतः परमषट्, षट् अत्रापि षड्भ्यो लुक् इत्यनेन प्रत्ययस्य लुक् भवति, जस्त्वं, प्रक्रिया समाना। परमषट् परमषट्णां गौणत्वे तु प्रियशशः, गौणत्वे षड्भ्यो लुक् इति सूत्रम्, एवं षट्चतुर्भ्यश्च इति सूत्रं च न प्रवर्तते।
अत्र तो बहुव्रीहि समासः वर्तते, अतः षट्शब्दार्थः गौणः। प्रियाः षट् यस्य सः, यस्य ते प्रियशशः, प्रियशशाम् इति तस्य बहुवचनम्। अत्र प्रत्ययस्य लुक् अपि नास्ति, नोडागमः अपि न वर्तते। अग्रे ऋत्वं प्रति शत्वस्य असिद्धत्वात् ससजुषो, अग्रिमः शब्दः पिपठिष् इति। पठधातोः सन् प्रत्यये कृते पिपठिष इति प्रातिपदिकं सिद्ध्यति। पिपठिषति, पिपठिष इति प्रातिपदिकं। तस्मात् प्रातिपदिकं न, अत्र पिपठिष इति धातुः। विपठिष इति धातोः क्विप् प्रत्यये कृते प्रत्यये सर्वे वर्णाः लोप्यन्ते। धातौ विपठिष इत्यत्र अकारस्य लोपः भवति। एवञ्च पिपठिष् इति प्रातिपदिकं लभ्यते। तस्मात् सुप्रत्ययः। हृण्याभ्यो इति लोपः। अत्र षकारः वर्तते चेदपि षत्वं तु अष्टमे अध्याये चतुर्थे पादे वर्तते। ततः प्रागेव ससजुषोरुः सूत्रमस्ति। अतः इदं षत्वम् असिद्धं ससजुषोरुः इति सूत्रदृष्ट्या। तस्मात् षत्वं कृतं दृश्यते चेदपि षत्वस्य असिद्धत्वात् ससजुषोरुः इत्यनेन रुत्तं भवति। अतः पिपठिर् इति रूपं सिद्ध्यति। तदेव लिखितमत्र, ऋत्वं प्रति षत्वस्य असिद्धत्वात् ससजुषोरुः इति ऋत्वम्। ऋत्वं ततः इदानीं रेफान्तः शब्दः इत्यतः उपधायाः दीर्घः पिपठीर् पिपठीः इति रूपं प्रथमाविभक्तेकवचने। पिपठीः इति रूपम्। दीर्घविधायकं सूत्रम् अग्रिमं वर्तते। रुवोरुपधाया दीर्घैकः रेफवान्तस्य रेफान्तस्य पिपठिर् इति रेफान्तः शब्दः। एवं वकारान्तस्य च धातोः उपधायाः इकः दीर्घः स्यात् पदान्ते। सुप्रत्ययस्य लोपे कृते पदान्तत्वं वर्तते। अतः उपधायाः दीर्घे पिपठीः इति रूपं। पिपठीः पिपठिषौ पिपठिषः, पिपठिषं पिपठिषौ पिपठिषः, पिपठिषा पिपठीर्भ्याम्। अत्र पुनः पदान्तत्वम् अस्ति। अतः ऋत्वं पूर्वस्य दीर्घः पिपठीर्भ्याम्। सप्तमी बहुवचने विसर्गः भवति। विसर्गस्य वा शरि इति सूत्रेण विकल्पेन विसर्गः एव। पक्षे सकारः भवति। पिपठीस् विसर्गस्य सकारः क्रियते चेत् पिपठीस् सु। विकल्पेन विसर्गः एव वर्तते। अतः पिपठीः सु वा शरि। ततः अग्रे इदानीम् अत्र सकारस्य षत्वं कर्तव्यम्। पिपठिष् इति आदिदेशिको धातुः वा इति प्रश्नः कृतः। सत्यम्, आदिदेशिकः धातुः, सन्नन्तः धातुः, अतः आदिदेशिकः धातुः अयम्। एवञ्च इदानीं षत्वं केन इति प्रश्नः। आदेशप्रत्ययोः इत्यनेन अत्र षत्वं न कर्तुं न शक्यते। किमर्थम्? इण्कुभ्यां परस्य प्रत्ययस्य सकारस्य षकारः। अत्र इण् पिपठि अत्र अस्ति इण्, प्रत्ययस्य सकारः अत्र वर्तते, मध्ये अन्यः कश्चन सकारः अस्ति। अतः व्यवधानम् अस्ति इत्यनेन आदेशप्रत्ययोः इति सूत्रेण षत्वं न प्राप्तम्।
तदर्थम् अग्रिमं सूत्रम् आरब्धं नुम् विसर्जनीय शर् व्यवायेपि एतैः प्रत्येकं व्यवधानेपि अर्थात् एतेषु येन केनचित् व्यवधानं भवतु इणुकुभ्यां परस्य सस्य मूर्धन्यादेशः भवति। प्रत्येकम् एकेन एव व्यवधानं भवेत्। एतेषु यदि द्वाभ्यां व्यवधानं भवति तदा षत्वं न भवति। नुम् विसर्जनीयः शर् एतेषु केनचित् एकेन व्यवधानम् अस्ति चेत् तदा षत्वं भवति। पिपठीस् सु इत्यत्र केवलं शरा व्यवधानम् अस्ति, एकः वर्णः एव वर्तते मध्ये, अतः किं भवति षत्वं भवति सकारस्य। पिपठीस् सु इत्यस्ति, तस्य षत्वे कृते पिपठीस् शु, ततः परं ष्टुनाष्टुः इत्यनेन ष्टुत्वे पिपठीषु इति एकं रूपम्। द्वितीये यत्र विसर्गेण व्यवधानं वर्तते तत्रापि नुम् विसर्जनीय इति पठितमस्ति। विसर्गेण व्यवधाने अपि षत्वं भवति, अतः अत्रापि षत्वे कृते पिपठीषु पिपठीः षु इत्यत्र अपि षत्वं सिद्ध्यति। एवञ्च रूपद्वयम्। अस्तु, प्रत्येकम् इति व्याख्यानात् अनेक व्यवधाने षत्वं न, एकेन वर्णेन एतेषु एकेन वर्णेन व्यवधाने एव षत्वं भवति, अनेक वर्ण व्यवधाने षत्वं न भवति। उदाहरणार्थं निम् स्व, इदं तु तिङन्तं रूपं वर्तते। तत्र निसि इति कश्चन धातुः, एवञ्च तस्य धातोः इदं लोट् लकारे मध्यमपुरुषे रूपं निम् स्व इति। अत्र इकारः अस्ति, इकारात् परम् अनुस्वारः वर्तते, अनुस्वारात् परं सकारः अस्ति, तस्य अग्रे स्व इति प्रत्ययः, प्रत्ययस्य सकारः वर्तते। एवञ्च प्रत्ययस्य सकारः पुनः इण, अनयोः मध्ये वर्णद्वयमस्ति, एकः अनुस्वारः अन्यः कश्चन सकारः वर्तते। एवं द्वाभ्यां वर्णाभ्यां व्यवधानं वर्तते अत्र। अतः एतादृशेषु उदाहरणेषु प्रत्ययस्य सकारस्य षत्वं न भवति। निंसे इत्यपि उदाहरणम्। अस्तु, नुम् ग्रहणं नुम् स्थानिक अनुस्वारोपलक्षणार्थं व्याख्यानात्। अत्र नुम् इत्यनेन नुमः स्थाने यः अनुस्वारः भवति सः लिख्यते। तेन इह न सुहिन्सु, सुहिन्सु इत्यत्र हिसि हिंसायाम् इति धातुः, तस्य अनुमागमः भवति चेत् हिंस् इति रूपं सिद्ध्यति। तस्मात् धातोः क्विप् प्रत्ययः कृतश्चेत् सुहिन् इति रूपम्। सुहिन्, हाँ, सुहिन्स्, सुहिन्स् इति प्रातिपदिकं सकारान्तं, सुहिन्स् इति प्रातिपदिकं, तस्मात् सप्तमी बहुवचने सु इति प्रत्ययः। अत्र प्रथमस्य सकारस्य लोपः भवति, संयोगान्तस्य लोपः इत्यनेन। एवञ्च सुहिन् सु इति स्थिते इदानीम् इकारः अस्ति इण्, मध्ये नकारः, तस्मात् प्रत्ययस्य सकारः। एवञ्च एकेन वर्णेन व्यवधानम् अस्ति। अयं नकारः कस्य, नुमः एव नकारः, अतः अत्र षत्वं भवेत् खलु इति प्रश्नः। एकः एव वर्णः वर्तते, सः नकारः नुमः नकारः अस्ति, धातोः नुमागमः भवति, अतः नकारः प्राप्तः। एवञ्च अत्रापि षत्वं भवेत् खलु इति चेत् अत्र षत्वं न भवति। किमर्थं, नुम् इत्यनेन नुमः स्वारे यः अनुस्वारः भवति तस्य एव ग्रहणम्। अत्र नुमः स्थाने अनुस्वारः न कृतः, तस्मात् अनुस्वारः नास्ति इति कारणेन नुम् विसर्जनीय षड्व्यवायेपि इत्यनेन षत्वम् अपि न भवति।
अतः नुम् ग्रहणं नुम् स्थानिक अनुस्वारोपलक्षणार्थम् अनुस्वारः एव गृह्यते नुमः स्थाने यः अनुस्वारः तस्य एव ग्रहणं मकारस्य स्थाने अनुस्वारस्य यदपि न गृह्यते नुमः स्थाने यः अनुस्वारः तेन व्यवधानेऽपि शब्दं भवति इत्येव अर्थः अस्तु किमर्थम् अत्र अनुस्वारः न भवति नकारः अस्ति खलु इति चेत् अपदान्तस्य नकारस्य अनुस्वारः विहितः अत्र सुप्रत्यये परे पदसंज्ञा अस्ति अतः अनुस्वारः अपि न भवति एवञ्च सुहिंसु इत्येव रूपं शक्त्वं नास्ति अस्तु एवं पुंसु इत्यत्रापि पुंस् शब्दस्य सप्तमी विभक्तिः अत्र मकारस्य स्थाने अनुस्वारः भवति पुं मकारस्य अनुस्वारः नुमः स्थाने यः अनुस्वारः तेन व्यवधाने एव शब्दम् इत्युक्तं मकारस्य स्थाने अनुस्वारस्य यदपि शब्दं न भवति अतः पुंसु इत्यत्रापि शब्दं नास्ति अतः एव न शर्ग्रहणेन गतार्थता शर् इत्यत्र अनुस्वारस्यापि ग्रहणं वर्तते अर्थात् अनुस्वारः विसर्गः अयोगवाहानां शर् प्रत्याहारेऽपि अन्तर्भावः अस्ति इति पूर्वं पठितम् अस्माभिः किन्तु अतः शर्ग्रहणेनैव अनुस्वारस्यापि ग्रहणं भवति तस्मात् पुनः नुं ग्रहणं किमर्थं पार्थक्येन इति चेत् तेन इष्टं न सिद्ध्यति किम् इष्टमस्ति नुमः स्थाने यः अनुस्वारः तस्यैव ग्रहणम् इष्टम् मकारस्य स्थाने अनुस्वारः चेदपि ग्रहणं नेष्टम् अतः यदि नुम् इति न पठ्येत तर्हि यत्र कुत्रापि अनुस्वारः भवतु तदा षत्वं स्यात् तन्नेष्टम् इत्यतः पृथक् पार्थक्येन नुं ग्रहणं कृतम् अतः शर्ग्रहणेन एव इष्टं सिद्ध्यति नुं ग्रहणं मास्तु इति वक्तुं न शक्यते तदेव उक्तम् अत एव न शर्ग्रहणेन गतार्थता सूत्रे शर् इत्यनेनैव अनुस्वारस्यापि ग्रहणं भवति अतः नुं ग्रहणं मास्तु इति वक्तुं न शक्यते अग्रिमः शब्दः चिकीर्ष कृ धातोः सन् प्रत्यये कृते चिकीर्ष इति सन्नन्तः धातुः तस्मात् कुप् प्रत्यये कृते चिकीर्ष इति प्रातिपदिकम् अत्र शकारः कृतः चेदपि शकारः असिद्धः इत्यतः रात्सस्य रेफात् सकारस्य लोपः इति सूत्रेण अत्र शकारस्य लोपे सूत्रेण सकारस्य लोपः विधीयते शकारः अस्ति चेदपि शकारः असिद्धः रात्सस्य सूत्रदृष्ट्या अतः लोपः भवति एवञ्च चिकीर् इत्यवशिष्टम् तस्य प्रथमविभक्तौ एकवचने सुप्रत्ययः आगतः तस्य लोपः कृतः रेफस्य विसर्गे चिकीः इति प्रथमाविभक्ते एकवचने रूपम् चिकीः चिकीर्षौ चिकीर्षः अस्तु अत्र वर्तते ततः सप्तमी बहुवचने चिकीर्षु इति रूपं रेफस्य विसर्गः न भवति रोह सुपि इति नियमात् रोह एव विसर्गः सप्तमी बहुवचने अतः चिकीर् इत्यत्र विद्यमानः रेफः रोह रेफः न किन्तु धातोः कृ धातोः तत्र आदेशः यदा इर् इति आदेशः भवति तदा अयं रेफः आगतः अतः रोह अयं रेफः न इत्यतः अर्थात् सदृशोरुः इति रुत्वम् अत्र न कृतं साक्षादेव रेफः आसीत् अतः अत्र रेफस्य विसर्गः न भवति रोह सुपि इति नियमात् न विसर्गः अग्रिमः शब्दः दम धातोः डोस् इति प्रत्ययः चेत् तत्र डित् डोस् प्रत्ययः एवञ्च ओस् इत्यवशिष्यते डित्वात् टिलोपः भवति अतः दम् इत्यत्र टिसंज्ञा अम् इत्यस्य तस्य लोपे द प्लस ओस् दोस् सकारस्य षत्वे दोष् इति प्रातिपदिकम्
बाहुः इत्यर्थः। एवञ्च दमेः डोस् अत्र वर्तते। दमेः डोस् डित्वसामर्थ्यात् लोपः षत्वस्य असिद्धत्वात् वृत्तविसर्गौ। अयं षकारः असिद्धः इत्यतः वृत्तं विसर्गः चेत् दोः इति प्रथमाविभक्तौ एकवचने। दोः दोषौ दोषः। पूर्वं पद्दन्नो मास् इति सूत्रं पठितमस्ति। तेन सूत्रेण टादौ प्रत्यये परे विकल्पेन दोषन्नादेशः विहितः। अतः भसंज्ञायां दोषन्नादेशः भवति चेत् तत्र दोषन् इति प्रातिपदिकम् अन् इत्यस्ति अन्ते। अतः अल्लोपोनः इति सूत्रेण अकारस्य लोपः भवति। राज्ञः इत्यत्र यथा तदा दोष्णः इति रूपम्। दोष्णा इत्येकं रूपं तृतीयाविभक्ति एकवचने। पक्षे दोषा इति रूपं भवति। अस्तु, विकल्पेन दोषन्नादेशः। दोषन्नादेशश्चेत् तत्र राजनशब्दवत् अल्लोपोनः इत्यनेन अकारस्य लोपः कर्तव्यः। अस्तु, अग्रिमः शब्दः विषधातुः। विषप्रवेशने इत्यस्मात् सन्, तस्मात् क्विप्। विषधातोः सन् क्रियते चेत् तदा विष विविष तस्य सकारे परे विविष षकारस्य षत्वं भवति। लिखामि वि वि ष स व्रश्च भ्रश्च इत्यनेन अस्य षकारस्य षकारः विविष स ततः षडोक्कस्य इत्यनेन षकारस्य ककारः भवति। अस्य सकारस्यापि षकारः भवति। एवञ्च विविक्ष इति विषधातोः सनि कृते विविक्ष इति सन्नन्तः धातुः। तस्मात् क्विप् प्रत्यये कृते विविक्ष इति प्रातिपदिकं। विविक्ष इति प्रातिपदिकात् सुप्रत्ययः। एवञ्च विविक्ष सुप्रत्ययस्य हल्ङ्याभ्यो इति सूत्रेण लोपः भवति। विविक्ष इत्यवशिष्यते। इदानीं विविक्ष इत्यत्र संयोगान्तस्य लोपः इत्यनेन विविक्ष षकारस्य लोपः भवति चेत् विविक् इति पुनः विविश् इत्येव भवति। किमर्थं विविक् इति आसीत् खलु इति चेत् इदानीं यदा षकारः षकारे परे षडोक्कस्य इत्यनेन कुत्वम् इत्युक्तम्। इदानीं षकारः एव निर्गतः इत्यतः पुनः षडोक्कस्य इत्यपि नास्ति। अतः पुनः पूर्वरूपं प्रति गच्छति। विविश् इति वर्तते। ततः व्रश्च भ्रश्च इत्यनेन पुनः षत्वं विविश्। झलां दशवन्ते विविड्। वावसाने विविट्। विविट् विड् इति रूपद्वयम्। प्रथमाविभक्ति एकवचने विविट् विविड् विविक्षौ विविक्षः इत्येवं रूपाणि भवन्ति। अस्तु, अग्रिमः तक्ष धातुः। तक्ष धातोः क्विप् प्रत्यये कृते तक्ष इत्येव प्रातिपदिकम्। तक्ष इत्यत्र तक् ककारः अस्ति। तक्ष अतः स्कोः संयोगाद्योरन्ते च स्कोः सकारः अथवा ककारः संयोगस्य आदौ भवति चेत् तत्र तयोः लोपः भवति। एवञ्च ककारः आदौ अस्ति संयोगस्य इति कारणेन स्कोः संयोगाद्योः इत्यनेन ककारस्य लोपे
षकारः अवशिष्यते तक्ष इति खलु धातु अतः तश् इत्यवशिष्यते तस्य चलां जशोन्ते इत्यनेन जस्त्वे तड् वावसाने तट् तड् इति रूपद्वयं मूले अस्ति तट् तड् तक्षौ तक्षः इत्येवं रूपाणि यत्र पदसंज्ञा अस्ति सर्वत्रापि स्कोः इत्यनेन प्रथमस्य ककारस्य लोपः भवति ततः अग्रिमः शब्दः गोरक्ष गां रक्षति इत्यर्थे रक्षधातोः कुप्रत्यये कृते गोरक्ष इति प्रातिपदिकम् अत्रापि एवमेव स्कोः इत्यनेन रक्ष ककारस्य लोपे गोरट् गोरट् गोरक्षौ गोरक्षः इत्येवं रूपाणि तक्षिरक्षिभ्यां ण्यन्ताभ्यां रक्षयति तक्षयति तक्षधातोः निच् एवं रक्षधातोः निच् तस्मात् ण्यन्ताभ्यां कुपि कुपितो स्कोः इति न प्रवर्तते स्को संयोगाद्योः इत्यस्य प्रवृत्तिर्न भवति किमर्थं न भवति झलि पदान्ते च इत्यस्ति तत्र तक्ष इति चेत् तक्ष धातोः निच् कुर्मश्चेत् तक्ष इ नेः लोपः भवति चेदपि यदा ककारस्य लोपः प्राप्तः स्कोः इत्यनेन तदा अस्य लुप्तस्य इकारस्य स्थानिवद्भावः वर्तते स्थानिवद्भावः वर्तते चेत् तदा तक्षि इति रूपं जातम् तक्षि इति अस्ति इति विचिन्त्य प्रक्रिया आलोचनीया भवति एवञ्च पदान्ते संयोगः नास्ति इकारः वर्तते चेत् पदान्ते संयोगः नास्ति पदान्ते संयोगः नास्ति चेत् ककारस्य लोपः अपि न भवति यदा संयोगादेः ककारस्य लोपः न भवति तदा संयोगान्तस्य लोपः इत्यनेन अन्त्यस्य शकारस्य एव लोपः अतः तक् इत्यवशिष्यते झलां जशोन्ते वावसाने तक् तग् इति रूपम् एवं गोरक्ष इत्यत्रापि निच् प्रत्यये कृते निचा व्यवधानात् स्थानिवद्भावात् तत्रापि स्को संयोगाद्योः इत्यनेन आदेः वर्णस्य लोपः न भवति एवञ्च अन्त्यस्य लोपे गोरक् गोरग् इति रूपद्वयं सिद्ध्यति अस्तु तदेव अत्र उक्तं क्विपि क्विपि तु स्कोः इति न प्रवर्तते निलोपस्य स्थानिवद्भावात् पूर्वत्रासिद्धे न स्थानिवत् इति तु नास्ति पूर्वत्रासिद्धे न स्थानिवत् इति खलु वर्तते स्को संयोगाद्योरन्ते इति सूत्रं त्रिपाद्यामस्ति अतः पूर्वत्रासिद्ध प्रकरणे विद्यमानं सूत्रं पूर्वत्रासिद्धीयं कार्यं चेत् स्थानिवद्भावः न वर्तते इति निषेधः अस्ति खलु इति चेत् तस्यापि अपवादः वर्तते पूर्वमपि दृष्टमस्ति तस्य दोषः संयोगादिलोप लत्व णत्वेषु पूर्वत्रासिद्धेन स्थानिवत् इति वार्तिकम् एतेषु न प्रवर्तते संयोगादिलोपविषये स्को संयोगाद्योः इति संयोगादिलोपसम्बद्धं सूत्रं तद्विषये पूर्वत्रासिद्धेन स्थानिवत् इति न प्रवर्तते अर्थात् स्थानिवद्भावः कर्तुं शक्यते संयोगादिलोपः चेत् संयोगादिलोप लत्व णत्वेषु णत्वे कर्तव्ये लत्वे च कर्तव्ये स्थानिवद्भावः नास्ति इति वक्तुं न शक्यते इति निषेधात् तस्मात् संयोगान्तलोपः एव अतः निजन्त तक्षिरक्षिभ्यां संयोगान्तलोपः एव प्रवर्तते तस्मात् तक् तग् गोरक् गोरग् इत्यादीनि रूपाणि भवन्ति अस्तु अग्रिमः शब्दः पिपक्ष अत्र पच धातोः पचति इत्यस्मात् सनि कृते पिपक्ष इति सनाद्यन्त धातुः सन्नन्त धातुः तस्मात् पिप् प्रत्यये पिपक्ष इति प्रातिपदिकम् विपक्ष इति प्रातिपदिकं भवति
स्कोः इति कलोपं प्रति कुत्वस्य असिद्धत्वा संयोगान्तलोपः स्कोः इत्यनेन अत्रापि पिपक् ककारः अस्ति संयोगस्य आदौ अतः कलोपः भवेत् किन्तु कलोपं प्रति कुत्वस्य असिद्धत्वात् किमुच्यमानम् अस्ति अत्र पिपच् अयं वस्तुतः पच धातुः पच धातोः सन् प्रत्यये परे अस्य चकारस्य चोः कुः इत्यनेन कुत्वं कृतम् अतः पिपक् इति रूपं सिद्धम् साक्षात् ककारः नास्ति चकारः आसीत् चोः कुः इत्यनेन कुत्वे पिपक् इति रूपं सिद्धम् अयं ककारः स्को संयोगाद्योः इति सूत्रदृष्ट्या सिद्धः अतः स्को संयोगाद्योः इति सूत्रदृष्ट्या अत्र चकारः एव अस्ति चोः कुः इति असिद्धम् एवञ्च तदेव उच्यते स्कोः इति कलोपं प्रति कुत्वस्य असिद्धत्वात् चोः कुः इति कुत्वम् असिद्धम् असिद्धत्वात् अत्र स्कोः इति सूत्रेण संयोगादेः ककारस्य लोपः न भवति यतः संयोग सूत्रदृष्ट्या तु संयोगस्य आदौ ककारः एव नास्ति चकारः अस्ति तस्मात् लोपः न भवति संयोगान्तस्य एव लोपः अतः पिपक् इति अवशिष्यते झलांशोऽन्ते वावसाने पिपक् पिपग् पिपग् पिपक्षौ पिपक्षः एवं विवक् इत्यत्रापि वचु धातोः वक्तुम् इच्छति इत्यर्थे सन् प्रत्यये कृते तत्रापि विवक्ष इति प्रातिपदिकं किन्तु तत्रापि चोः कुः इत्यनेनैव कुत्वम् अतः कुत्वम् असिद्धम् इत्यतः स्को संयोगाद्योः इत्यनेन ककारस्य लोपः न भवति एवं दिथक् इत्यत्र दध धातोः सन् प्रत्ययः दग्धुमिच्छति इत्यर्थे दिधक्ष इति सन्नन्त धातुः अत्र दिदघ किमासीत् दिदघ दि द दह खलु दि दिधक्ष दीथ इति भवति दी ध घ स इति स्थिते अत्र घकारस्य चर्त्वं खरिच अतः दिथक् इति रूपं भवति दिथक्ष इति प्रातिपदिकं सिद्ध्यति दिथक्ष इति धातुः तस्मात् पिप्रत्यये कृते दिथक्ष इति प्रातिपदिकम् अत्र खर खरिच इत्यनेन चर्त्वे कृते ककारः आगतः इदं चर्त्वम् असिद्धम् इत्यतः स्को संयोगाद्योः इत्यनेन ककारस्य लोपः न भवति अतः चर्त्वविधायकं सूत्रम् अन्ते अस्ति त्रिपाद्यां स्को संयोगाद्योः पूर्वमेव वर्तते अतः चर्त्वस्य असिद्धत्वात् स्कोः इति सूत्रदृष्ट्या अत्र घकारः अस्ति अतः ककारस्य लोपः न भवति तस्मात् संयोगान्तस्य लोपः इत्यनेन सकारस्य एव लोपः अतः दिथक् दिथक् इति रूपम् अस्तु इति षकारान्त शब्दाः बहवः शब्दाः अत्र दर्शिताः वर्तन्ते षकारान्ताः सर्वत्र सन्नन्त रूपाणि स्वीकृत्य विशेषेण दर्शितं पिपठिष् इत्यतः आरभ्य पिपठिष् इत्यपि इतः पूर्वमेव रत्नमुष् इत्यादि केचन शब्दाः षकारान्ताः धातोः प्रत्ययः कृतः अन्यत्र सन्नन्तेभ्यः कुप् प्रत्यये कृते कथं प्रक्रिया इति स्कोः इति लोपः कुत्र भवति कुत्र न भवति इति विचारमाश्रित्य प्रक्रिया दर्शिता अस्तु अग्रे सकारान्ताः एतेषां विषये अग्रिमे पाठे पश्यामः किञ्चित् शीघ्रं समापयामि अद्य अग्रिमे पाठे इदं प्रकरणं समाप्य हलन्त स्त्रीलिङ्ग प्रकरणस्य आरम्भं कुर्मः प्रश्नः अस्ति वा कुत्रापि अस्तु तर्हि समापयामः
मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च व्याकरणसिद्धान्तकौमुदीयं विरच्यते।